So what I was thinking is today we'll do the ninth Dashakam. We'll start with that, and the meanings are left out. That I was thinking if I could give you the recording of the meaning, okay, so that we can keep practicing this. And May month we won't be having the class, so uh, during that time probably you can practice more. So I would like to finish more number of dashakams. At least let us see how much we are able to do. Okay. Okay. So today we'll do the ninth one. Start with the dhyana shlokams. Purna Chandraji, you do the dhyana shlokas. Yes, ma'am. Om Namo Bhagavate Vasudevaya. Narayana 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 Narayana. Om Shri Guruvayurappa Sharanam. Om Shri Hare Namaha. Swamiye Sharanamayyappa. Adhajanana Patmatam Gajananam Mahadnisham. Hare Kadantam Bhaktanam Ekadantamapasvahe. Om Shri Mahaganapatiye Namaha. Jnananandamayam Devam Nirmalaspatikakriti. Adharam Sarvavidyanam Hayagriva Upasvahe. Om Shri Hayagriva Namaha. सरस्वती नमस्तुभ्यं भरते कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्गौतमे सदा ॐ श्री महासरस्वती नमः पीताम्बरधरविराजितचक्र कौमोदकी सहसिजं करुणा समुद्रं नादासहायमतिसुन्दर मन्दहासं वातालयेशं विदादयामि श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव मोक्षात्तिसारम्य भक्तवताप्यगद्योः नारायणीयमहेत महो विहित्वा मायामयोगपरितप्तजनाय योगात् नारायणः नमोऽस्तु तस्मै नमोऽभ्यहस्तूनि नमः पृष्ठं न सिद्धिलाभं हरीशकांक्षे न शल्यमन्दस्मृतिसुन्दरं ते मुकाम्बुलं दर्शय श्रीहरे Shri Hare Namaha. Okay. We'll start with the ninth one. Lakshmi ji. See this. Yes, ma'am. This tune we call it as Ashtapati Ragam. Okay. Uh, okay. So when we say that, this is the tune that we are referring to. There is no such. I'm not talking about any actual ragam or something. Just the tune. It is based on that. That's it. Okay. So this is Brahmanaha Tapaha Bhuvana Nirmitah Cha. So this is the whole Srishti Varnana. The Brahma is doing tapaha and then the whole Srishti is happening. Okay. So that is what it is about. This one goes like this. स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्. Okay, this is how it will go. We'll do it slowly. You might feel this to be a little difficult. Okay. Okay. Lakshmi ji will start with you. Sthitasya kamalodbhavas. स्थितस्य कमलोद्भवस्तव
Tell this 2 times first. Sthitas kamalodbhavas. स्थितस्य कमलोद्भवस् स्थितस्य कमलोद्भवस् तव हि नाभिपङ्केरुहे तव हि नाभिपङ्केरुहे तव हि नाभिपङ्केरुहे I'll tell this whole line. Sthitasya kamalodbhavas tava hi naभिपङ्केरुहे स्थितस्य कमलोद्भवस् तव हि नाभिपङ्केरुहे Very nice. स्थितस्य कमलोद्भवस् तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ कुतस्विदिदमं कुतस्विदिदमम्बुधौ कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् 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 कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् Very nice. कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् उदितमित्यनालोकयन् Very nice. Next. तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः कुतूहलात् प्रतिदिशं विवृत्ताननः Very nice. तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः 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 Very nice. विवृत्ताननः Why? Because vivrit it, there is a it sound in between. विवृत्ताननः Vivrittanana. चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् चतुर्वदनतामगात् चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् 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 चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् Very nice. So we'll do this. स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन्. Say. स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन्. Very nice. Very nice. तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगाद् विकसदष्टदृष्ट्यम्बुजाम्. तदीक्षणकुतूहलात् प्रतिदिशं
विवृताननं विवृताननं चतुर् विवृत्ताननः विवृता विवृता नाननः विवृत्ताननः विवृत विवृत् विवृत्ताननः विवृत्ताननः तदीक्षणकुतूहलात् प्रतिदिशं विवृताननः चतुर्वदनतामगात् विगसदश्च दृष्ट्यम्बुजाम् Very nice. All 4 lines you tell. स्थितस्तस कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदधमम्बुधौ उदितमित्यनालोकयन् कयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृताननं विवृत्ताननः ननः तदीक्षणकुतूहलात् प्रतिदिशं विवृताननः चतुर्वदनतामगात् विगसदश्च दृष्ट्यम्बुजः दृष्ट्यम्बुजाम् दृष्ट्यम्बुजां चतुर्वदनतामगात् विगसदश्च दृष्ट्यम्बुजाम् Very nice, beautiful. Kamalaji, can you tell this? Yes, ma'am. स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विविधमम्बुधौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्. Very nice. Second one you tell. Yes, ma'am. महार्णवविघूर्णितं कमलमेव तत् केवलम् महार्णवविघूर्णितं कमलमेव तत् केवलम्. Very nice. महार्णवविघूर्णितं कमलमेव तत् केवलम्. Because your pronunciation is good, I would like you to say maharna na. Similarly here it is ghurna ghurnitam na moonu suri na poduvola and madri maharna. Okay. Maharnava vighurnitam kamalameva tat kevalam. महार्णवविघूर्णितं कमलमेव तत् केवलम्. महार्णवविघूर्णितं कमलमेव तत् केवलम्. विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. Wonderful. कएष कमलोदरे महति निस्सहायो ह्यहम्. कएष कमलोदरे कएष कमलोदरे महति निस्सहायो ह्यहम्. Very nice. कएष कमलोदरे महति निस्सहायो ह्यहम्. Very nice, very nice. कुतुस्विदधमम्बुजं
समजनीति चिन्तामगात् कुतस्विदि कुतस्विदधिमम्बुजम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. Wonderful. One more time you say the last line. कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. Beautiful. We'll do the first two lines. महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. महार्णवविगूर्णितं कमलमेव तत् केवलं विलोक्य तदुपा. செகண்ட் லைன் டியூன் மட்டும் மாத்திருச்சு. அந்த பழைய டியூன் வந்துச்சு. இல்ல செகண்ட் லைன் மேம். विलोक्य तदुपाश्रयं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. Very nice. One more time. महार्णव विघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. Wonderful. कएष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. कयेष कमलोदरे महति निस्सहायो ह्यहम्. In that wait a minute. कएष कमलोदरे महति निस्सहायो ह्यहं महति निस्सहायो ह्यहं. அவ்வளவுதான். कयेष कमलोदरे महति निस्सहायो ह्यहम् निस्सहायो ह्यहम्. Very nice. महति निस्सहायो ह्यहम्. कयेष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. Wonderful. All the lines together. महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. कयेष कमलोदरे महति निस्सहायो. Where you are getting this problem is you say when you say sahayam you are going for that. It is only sahayam. Okay, sahayo. कयेष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. Wonderful. Next, Anita ji. महार्णवविगूढितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन्. क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. Very nice. Third one you tell. Yes, ma'am. अमुष्य हि सरोरुह किमपि कारणं सम्भवेद्. अमुष्य हि सरोरुह किमपि कारणं सम्भवेत्. अमुष्य हि सरोरुह किमपि कारणं सम्भवेत्. इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना.
इति स्मकृतनिश्चयः निश्चयस् से निश्चयस् इति स्मकृतनिश्चयस् खलु नालरन्ध्राध्वना wait इति स्मकृतनिश्चयस्स खलु निश्चयस्स खलु immediately there is a sa okay इति स्मकृतनिश्चयस्स खलु once more ma'am correct इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना I know this is a little tough one इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना very nice one more time you say इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना very nice third line स्वयोगबलविद्यया समवरूढवान् प्रौढधीः स्वयोगबलविद्यया समवरूढवान् प्रौढधीः स्वयोग्यबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् very nice so we'll tell this अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना अमुष्य हि सरो किमपि कारणं सम्भवेत् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् Ma'am, where did I go wrong? I didn't get it. अमुष्य हि सरोरुहः अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना very nice स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् very nice 4 lines together अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्मकृतनिश्चयस्स खलु इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् very nice Anandaji thank you next प्रेमा जी नमस्कारं मैडम ये चलो थर्ड वन रिपीट करना है सॉरी ओके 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 मैडम हाँ अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्मकृतनिश्चयस्स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् very nice the fourth one you repeat okay ओके मैडम ओके ततः सकलनालिका विवरमार्गगो मार्गयन् ततः सकलनालिका
विवरमार्ग गोमार्गयन् ततः सकलनालिका विवरमार्ग गोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्. Madam, 1 minute. Somebody is calling. Okay, go. We are waiting. Okay. Hello. Okay, madam. I will repeat. You ready? Okay, madam. Next. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः निवृत्य कमलोदरे शुकनिषण्ण एकाग्रधीः Very nice. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही समाधिबलमाददे भवदनुग्रहैकाग्रही बलमाददे भवदनुग्रहैकाग्रही. Very nice. We'll do two lines. ततः सकलनालिका विवरमार्ग गोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् ततः सकलनालिका विवरमार्ग गोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्. ततः सकलनालिका विवरमार्ग गोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही. 4 lines together. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही. Now full na. Full. ततः सकलनालिका विवरमार्ग गोमार्गयन् प्रयस्य सदवत्सरं किमपि नैव सन्दृष्टवान्. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही. भवदनुग्रहैकाग्रही. Very nice. Thank you, Ji. Thank you. धन्यवाद. The fourth one. Yes, ma'am. ततः सकलनालिके विवरमार्ग गोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्. निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः
निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधि बलमात्मदे भवदनुग्रहैकाग्रही tell that line repeat yeah समाधि बलमात्मदे भवदनुग्रहैकाग्रही correct भवदनुग्रहैकाग्रही okay then this one next fifth one also you repeat शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् शतेन परिवत्सरैर्दृढसमाधिबलो बन्धोल्लसत् Allah should be stressed, Bhola. which one bandhollasat okay Satena parivatsarai dhrudha samadhi bandho lasat प्रबोध विशदीकृतः खलु पद्मिनी संभवः प्रबोध विशदीकृतः खलु प्रबोध विशदीकृतः खलु पद्मिनी संभवः प्रबोध विशदीकृतः खलु पद्मिनी संभवः प्रबोधविशदीकृतः खलु पद्मिनी संभवः wonderful प्रबोधविशदीकृतः खलु पद्मिनी संभवः प्रबोधविशदीकृतः खलु पद्मिनी संभवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा wait I'll tell again अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा correct अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा It is like what we are doing here is when we are chanting, what we do is charam here, adrishta charam im plus adbhutam. Okay, so it becomes adrishta charam plus adbhutam. So how do we say adrishta charam adbhutam? Okay, similarly here also it becomes like this, rupam then antardrisha. Okay, so we say rupam antardrisha. Got it? अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा That's it. व्यचष्ट परितुष्टधी. Sorry, anybody said anything? व्यचष्ट परितुष्टधीर्भुजगभोगभागाश्रयम् व्यचष्ट परितुष्ट व्यचष्ट परितुष्टधीर भुजगभोगभागाश्रयम्
व्यचष्ट परितुष्टदिर्भुजगभोगभागाश्रयम् व्यचष्ट परितुष्टदिर्भुजगभोगभागाश्रयम् Here dhi is व्यचष्ट dirgham. भागाश्रयम् No, here paritushta dhihi. Dhihi is dirgham. Okay. Vyachashta paritushta dhir. Okay. Not tushta dhir. Rasa is It is coming. not. It Dhir. is not tushta dhir. Dhir. Okay. Dhir. यचश्च परितुष्टदीर्भुजग भोगभागाश्रयम् Yes. Very good. यचश्च परितुष्टदीर्भुजग भोगभागाश्रयम् Very nice. शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनीसम्भवः. शतेन परिवत्सरैर्दृढ समाधिबन्धोल्लस प्रबोधिविशदीकृतः स खलु पद्मिनीसम्भवः शतेन परिवत्सरैर्दृढ समाधिबन्धोल्लस प्रबोधविशदीकृत स खलु पद्मिनीसम्भवः. Very nice. अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधी. Okay, here you have to be careful. Vyachashta paritushtadir bhujagabhogabhagashrayam. अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यचष्ट परितुष्टदीर्भुजगभोगभागाश्रयम्. Very nice. अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यचष्ट परितुष्टदीर्भुजगभोगभागाश्रयम्. 4 lines together. सतेन परिवत्सरैर्दृढसमाधिबन्धोल्लस प्रबोधविशदीकृत स खलु पद्मिनीसम्भवः. अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशः यचष्ट परितुष्टदीर्भुजग भोगभागाश्रयम्. Wonderful. Very nice. Lakshmi ji, Yes, ma'am. tell this one. सतेन परिवत्सरै दृढसमाधिबन्धोल्लसत् Here, listen. प्रभो Wait. शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत्. Tell again. सतेन परिवत्सरै दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः सकलु पद्मिनी सम्भवः. अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टदीर्भुजगभोगभागाश्रयम्. Very nice. Very nice. Okay. Now, Kamala ji. No, not Kamala ji. Sorry, Anita ji. The first one. Anita ji, you're on mute. Ma'am, first shloka. First one. स्थितस्कमलोद्भवस्तव हि नाम Wait. Sthitas Kamalodbhava. Sthitas. स्थितस्तकमलोद्भवस्तव हि नाहि पङ्केरुहे कुतस्विदमम्बुधौ उदितमित्यनालोकयन्.
तदीक्षण कुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदृष्टदृष्ट्यम्बुजाम्. Very nice. Kamala ji, second one. Yes, ma'am. महार्नवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् कयेश कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. You said this, right? Yes, ma'am. No, not you then. Wait. Prema ji, you say the second one. Prema ji, are you there? Okay, no problem. Purna Chandra Madam, ji. next one I will read it. Some electrician came. That's it. Acha. Okay. Purna Chandra ji, you do the second one. महार्णवि पूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु आलोकयन् कयेश कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्. Very nice. कुतस्विदिदमम्बुजं कुतस्विदिदम्बुजं समजनीति चिन्तामगात्. कुतस्विदि अम्बुजं समजनीति चिन्तामगात्. Okay. Okay, ma'am. Next one. Lakshmi ji, say the third one. अमुष्य हि सरोरुहे किमपि कारणं सम्भवेत्. Wait, there is no saroruhe. Okay. Amushya hi saroruha. Okay. अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयस्य खलु Nischaya sakhalu. Like that. इति स्म कृतनिश्चयस्य सकलु नालरन्तरात्मना Nalarandhradvana. नालरन्ध्रात्मना इति स्म कृतनिश्चयः सकलु नालरन्ध्रात्मना सयोगबलविद् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान्. Very nice. Madam, next one aham vadami. Otherwise, this is I will read it. Okay. Which one, madam? Tatas. You had done this, no? Yes. That is why. I am repeating this amushya. Wait. You do the last one. Fifth Okay. one. Fourth one. Who has not done? Let them do. Who didn't do, ma? Kamala ji. Yes, ma'am. ततस्तकलनालिका विवरमार्गगोमार्गयन् प्रयत्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रतिः
समाधिबलमाददे भवदनुग्रहैकाग्रही. Very nice, beautiful. Now Premaji, you do the fifth one. Okay. Shadena parivatsaraidruda samadhi bandholasat prabodha vishadikrutasya kalubadmini sambhavaha adrushka saram adbudam tavahi rupam andaratrusha vyachashta paridushta dirbhujagaboga bhagasrayam. The last line. Vyachashta. Okay. Vyachashta paridushta dirbhujagaboga bhagasrayam. Very nice, beautiful. Dhanyavad. Purna Chandraji, the Samapana shlokas you do. Ma'am, I have a small request. Can you please repeat all the 5 shlokas together so that Now? we can Okay, I'll do that. a tune we can get it easily. No problem, I'll just do that. स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयस् स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतस् स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम्. Okay? Thank you. Do the Samapana slow. Yes, please. You're on mute. Namami Tell. Namami Narayana Bhavapankajam Naroni Narayana Pujanam Sada Sadani Narayana Namadirmalam Smarani Narayana Tattvamavyayam Narayana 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 Shri Krishna Govinda Hare Murare Venata Narayana Vasudeva Shri Krishna Govinda Hare Murare Venata Narayana Vasudeva Shri Krishna Govinda Hare Murare
लीलाकलारायण वासुदेवा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्. Hari Om Tat Sat. We'll meet in the next Ma'am, class. can we have this YouTube recording for our practice, ma'am? Yeah, sure, absolutely. I'll send it now.